ओम श्री गणेशाय नमः। श्री हनुमद्भुजंग स्तोत्र। उदरान्तरंगं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजंग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरंगं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजंग
प्रयातं प्रभाते प्रदोषे दिवा चार्धिरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरङ्गं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत् प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धिरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरङ्गं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत् प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता
रामकार्याय तुभ्यं नमस्ते कृत ब्रह्मचर्याय तुभ्यं हनुमद्भुजंग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरंगं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजंग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरंगं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय
त्ववाहाय तुभ्यं नमस्ते महावज्र देहाय तुभ्यं नमस्ते कृता राम कार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद भुजंग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे चमर्त्यः पठन देशिको पीह मुक्तांतराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरंगं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्र देहाय तुभ्यं नमस्ते कृता राम कार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद भुजंग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे चमर्त्यः पठन देशिको पीह मुक्तांतराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरंगं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी
च लङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरङ्गं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी च लङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरङ्गं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं
हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे
मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरङ्गं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत् प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति उदरान्तरङ्गं सदा राम भक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत् प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं
रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं
प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं
त्रिलोकी मृगाङ्कं क्षणाद्भास्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगतक्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाथे सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यादितेयः स्तुतो मर्त्यसङ्घः निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारी नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृता ब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् देशिको पीह मुक्तान्तराय सदा सर्वदा राम भक्तिं प्रयाति।